गणेशपुराणं क्रीडाखण्ड अष्टादशोऽध्यायः। कपटिदैत्यस्य वधः। व्यास उवाच अपरेहणि सम्प्राप्ते का कथा समपद्यत तामे कथय लोकेश शृण्वस्तृण्यामि न क्वचित्। क उवाच शृणुष्व वहितो ब्राह्मन् कथयामि समासतः विनायक कृतां दिव्यां कथां पापनोदिनीम्। उदिते तु दिवानाथे नित्यकर्म समाप्यताम् क्रीडार्थमगमद्बालो राजा भद्रासनं तया। दैत्योऽथ ब्राह्मणो भूत्वा ज्योतिषशास्त्रविशारदः तालीयं पुस्तकं वामे मालां दक्षे करे दधत्। पाटलं परिधानं च शिरोवस्त्रं महत्तरम् गोपीचन्दनसम्भूतां तिलकान् 12 च। अतिदीर्घतमश्मश्रु राजकामान् नृपान्तिकं समीपमागतं यावत् तावद् राजा न नामतम्। उत्थाय तं समीपे स श्वासने सन्न्यवेशयत् प्रपच्च कुशलं तस्मै कार्यं चागमनं कुतः। किं च ते नाम विप्रेन्द्र किं ज्ञानं किं च ते तपः वद सत्यं मुने कृत्वा कृपां मयि कृपानिधे। क उवाच एवं पृष्ठ स तेनाशु दत्त्वाशीर्वचनं पुरा अनुक्रमेण सकलं निजगाद महामुने। हेमज्योतिर्विदित्येवं नाम मे नृपनन्दन गन्धर्वलोकादायातो वस्तं तव समाश्रये। भूतं भवद्भविष्यं च शान्तिकानि च वेद्म्यहम् प्रश्नांश्च कथयिष्यामि यान्यांस्त्वं पृच्छसे नघ। अरिष्टान् यत्र जातानि ज्ञातानि तानि मे नृप भाविते दुष्टचिह्नं च विज्ञायाहं समागतः। त्वदाश्रयेण वस्तुं मे वाञ्छास्ति नृप सत्तमा। नृप उवाच किन्निमित्तम् अरिष्टानि जायन्तेऽत्र महामुने अग्रेऽपि कानि भाविनि सत्यमेव वदस्व मे। तव प्रतीतो जातायं स्थापयिष्ये निजे गृहे वृत्तिं च कल्पयिष्यामि योगक्षेमकरीं तव। गणक उवाच यावत् विनायकस्तेऽस्ति गृहे कश्यपनन्दनः तावत् विघ्नानि जायन्ते यतो विघ्नादीपस्तु सः। असञ्चारे वनं चैनं त्यक्त्वा याहि नृपात्मज न भविष्यति विघ्नं ते नगरे वा गृहेऽपि च। अस्मिन् स्थिते जलं सर्वं नगरं प्लावयिष्यति तस्मिन् कथञ्चिन्नष्टे तु पर्वता वायो नोदिताः चूर्णयिष्यन्ति नगरं नृप नास्त्यत्र संशयः। एतत् कथं न जानीषे पूर्वं नासन्नुपद्रवाः राज्ञा विश्वसितव्यं नो कपटे लुब्धकेषु च।
अतिशूरे स्वोकटे च स्वात्मपातं प्रपश्यत एते घ्नन्ति च राजानं राज्यकामा महाशयाः एतत् कथयितुं यातो ज्ञात्वा राज्यच्युतिं तव हितमवश्यं हि वक्तव्यं जानता नृपे विविच्य नृप मे वाक्यं यथेच्छसि तथा कुरु कवच एवमाकर्ण्य तद्वाक्यं राजा तं पर्यभाषत राजोवाच अतीतानागतज्ञानादुक्तं सर्वं त्वया मुने मिथ्यैव भासते मह्यं तत्त्वज्ञाने प्रपञ्चवत् त्वदुक्तप्रत्यये जाते दास्यामि वेतनं तव न ज्ञातो बालकश्चायं त्वया गणकसत्तमा ब्रह्माणं कमलाकान्तम् अपरं शूलिनं हरम् जनयिष्यति वाञ्छा चेत् ब्रह्माण्डानि बहूनि सह यदि ते निश्चयो वाक्ये स्वकीये ब्राह्मणोत्तम नयैनं गहनं घोरं त्यक्त्वैनं पुनरेहि च लोकद्वेषकृतोनेन निहता बलवत्तराः स्वदेष्टारं कथमयं न जाने स्थापयिष्यति अनिष्टमस्य मनसि न वयं चिन्तितुं क्षमाः अनेन नगरी राज्यं त्रातमुत्पाततो बहुः करोतीन्द्रमणीन्द्रं वा शक्तं लघुं गुरुम् उच्चं नीचं तथा नीचम् उच्चमीशमनीश्वरम् संश्रुत्य वाणीं नृपतेर्गणको भूतृषारुणः राजानं पुनरारेभे वक्तुं किञ्चित् अवाङ्मुख मया तव हितं प्रोक्तम् अनिष्टं तव भासते न जातु लङ्घयेत् कोऽपि भावि सृष्टुं तथेतरत् नृपते दर्शयैनं मे बालकं लक्षणानि ते कथयिष्ये ततो बालान् सर्वाणाकारयन् नृपः अग्रे विनायकप्राप्तो धावमानास्ततोऽखिलाः गणकं स नमस्कृत्य पप्रच्छ कुत आगतः सामुद्रलक्षणज्ञोऽसि ज्योतिषशास्त्रविशारदः भूतभावि भविष्यज्ञ वद मे भाग्यजं फलम् कवच सधैर्यं बालवाक्यं तत् आकर्ण्य कपटी द्विजः तर्कयामास मनसि कथं स्वस्ति गतिर्भवेत् अनेन निहता दुष्टा बलिनोऽनेकरूपिणः शिशोर्हस्तं गृहीत्वा स वदति स्म शुभाशुभम् चतुर्षु दिवसेषु त्वं कूपमध्ये पतिष्यसि चेन्निर्गत कथंचित् त्वं सिन्धौ मज्जनमेष्यसि ततोऽपि जीवितश्चेतो ध्वान्तमग्नो भविष्यसि ततोऽपि जीविते शैलस्त्वयि कोऽपि पतिष्यति महान्तो कालपुरुषो जीवन्तं भक्षयिष्यतः एतान्यरिष्टानि तव भविष्यन्ति न संशयः प्रतीकारं ब्रवीमि यत्र निर्भयार्थं कुरुष्वतं ततोऽन्यत्र मया सार्थं याहि दिनचतुष्टयम् पुनरत्र नयिष्यामि शपथो मे तच्छाङ्घ्रिजः
निशम्य वाचं बालोऽसौ जगामान्तगृहं शनीः राज्ञो हस्तात् प्रगृहयाशु मुद्रिकां रत्ननिर्मितां कृत्वा तां स्वखरे बालो वदति स्म द्विजं प्रति गणकाशो वदत्वं नो गतं वस्तु महत्तरं केन नीतं तदा प्राप्तं भूयात्ते प्रत्ययो भवेत् इत्युक्त स तु बालेन विचार्य जनसंसदि बभाणहास्यवदनो मुद्रिका यदि लभ्यते ममैव यदि देया स तदेदानीं ब्रवीम्यहं तथेति बालकेनोक्ते तवैव करगेति स इत्थमुक्तो जिह्वेश धरिणा वाडवेन स तया मन्त्रितया बालो न्यवधीतं हृदिक्षणात् सत्तया भिन्नहृदय वज्राहत इवाचलः निपपात धरापृष्ठे चालयन् वसुधामृशम् पतत तस्य देहेन चूर्णितं नगरं कियत् काशीराजो जना सर्वे आश्चर्यं मेनिरेतदा जहर्षुर्देवता सर्वाः पुष्पवृष्टिं सुचक्रिरे स्वर्गभुवात्ये घोषैर्द्योर्व्याप्ता भूतलं तदा जनावुचुः कथं ज्ञातो नेन दुष्ट ब्राह्मणो ब्रह्मवेषभृत् राज्ञापि न कृतं दैवात् वाक्यं तस्य दुरात्मनः अयं बालो न मन्तव्यो भूभारहरणे मरः अवतीर्ण कश्यपस्य गृहे सौ करुणानिधिः मुद्रिकाघातमात्रेण कथं प्राणान् जहो बली इत्युक्त्वा पुपोजुः सर्वे नेमुस्तं तुष्टुवुर्जगुः ददौ दानानि विप्रेभ्यो राजा राजीवलोचनः द्विजचारणबन्दिभ्यो दिनेभ्यश्चाप्यनेकशः नागरान् मानयित्वा तान् विससर्ज ततः सभाम् बालोऽपि बालकं रन्तुं ययो पूर्ववदज्ञवत् बालोऽपि बालकं रन्तुं ययो पूर्ववदज्ञवत् इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते कपटी दैत्यवधो नामाष्टदशोऽध्यायः।